अथ त्रिनवतितमः सर्गः। तया महत्या यायिन्या ध्वजिन्या वनवासिनः अर्दिता यूथपामत्ताः सयूथाः सम्प्रदुद्रुवुः ऋक्षाः पृषतमुख्याश्च रुरवश्च समन्ततः दृश्यन्ते वनवाटेषु गिरिष्वपि नदीषु च। स सम्प्रतस्थे धर्मात्मा प्रीतो दशरथात्मजः भृतो महत्या नादिन्या सेनया चतुरङ्गया सागरौघनिवासेन भरतस्य महात्मनः महीं संचादयामास प्रावृषिद्यामिवाम्बुदः तुरङ्गौघैरवतत वारणैश्च महाबलैः अनालक्ष्या चिरं कालं तस्मिन् काले बभूवसा। स गत्वा दूरमध्वानं सम्परिश्रान्तवाहनः उवाच वचनं श्रीमान् वसिष्ठं मन्त्रिणाम्बरम्। यादृशं लक्ष्यते रूपं यथा चैवं मया श्रुतं व्यक्तं प्राप्ताः स्मतं देशं भरद्वाजोऽयमब्रवीत्। अयं गिरिश्चित्रकूटस्तथा मन्दाकिनी नदी एतत्प्रकाशते दूरान्नीलमेघनिभं वनम्। गिरेः सानूनि रम्याणि चित्रकूटस्य सम्प्रति वारणैरवमृद्यन्ते मामकैः पर्वतोपमैः। मुञ्चन्ति कुसुमान्येते नगाः पर्वतसानुषु नीला इवातपापाये तोयं तोयधराघनाः। किन्नराचरितं देशं पश्य शत्रुघ्नपर्वते हयैः समन्तादाकीर्णं मकरैरिव सागरम्। एते मृगगणा भान्ति शीघ्रवेगाः प्रचोदिताः वायुप्रविद्धाः शरदि मेघजाला इवाम्बरे। कुर्वन्ति कुसुमापीडाञ्छिरश्रु सुरभीनमी मेघप्रकाशैः फलकैर्दाक्षिणात्या नरा यथा। निष्कूजमिव भूत्वेदं वनं घोरप्रदर्शनम् अयोध्येव जनाकीर्णा सम्प्रति प्रतिभाति मे। हुरैरुदीरितो रेणुर्दिवं प्रच्छाद्य तिष्ठति तम्बहत्यनिलः शीघ्रं कुर्वन्निव मम प्रियम्। स्यन्दनांस्तुरगोपेतान् सूतमुख्यैरधिष्ठितान् एतान् सम्पततः शीघ्रं पश्य शत्रुघ्नकानने। एतान् वित्रासितान् पश्य बर्हिणः प्रियदर्शनान् एवमापततः शैल मधिवासं पतत्रिणः। अतिमात्रमयं देशो मनोज्ञः प्रतिभाति मे तापसानां निवासोऽयं व्यक्तं स्वर्गपथो नघ। मृगा मृगीभिः सहिता बहवः पृषता वने मनोज्ञरूपा लक्ष्यन्ते कुसुमैरिव चित्रिताः। साधुसैन्याः प्रतिष्ठन्ताम् विचिन्वन्तु च काननम् यथा तौ पुरुषव्याघ्रौ दृश्येते रामलक्ष्मणौ। भरतस्य वचः श्रुत्वा पुरुषाः शस्त्रपाणयः बिभिषुस्तद्वनं शूरा धूमाग्रं ददृशुस्ततः। ते समालोक्य धूमाग्र
मूचुर्भरतमागता नामनुष्ये भवत्यग्निर्व्यक्तमत्रैव राघवौ अथ नात्र नरव्याघ्रौ राजपुत्रौ परन्तपौ अन्ये रामोपमाः सन्ति व्यक्तमत्र तपस्विनः तच्छ्रुत्वा भरतस्तेषाम् वचनम् साधुसम्मतम् सैन्यानुवाच सर्वांस्ता न मित्रबलमर्दनः यत्ता भवन्तस्तिष्ठन्तु नेतो गन्तव्यमग्रतः अहमेव गमिष्यामि सुमन्त्रो धृतिरेव च एवमुक्तास्ततः सैन्यास्तत्र तस्थुः समन्ततः भरतो यत्र धूमाग्रम् तत्र दृष्टिसमादधत् व्यवस्थिताया भरतेन सा च मु निरीक्षमाणापि च भूमिमग्रतः बभूव हृष्टा न चिरेण जानति प्रियस्य रामस्य समागमं तदा इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 93वः सर्गः